अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। सीमा सशस्त्रबलेन वर्धितम् अवधानम्। स्थितिं समाधातुं सेनायै स्वातन्त्र्यमस्ति समुद्घोषितम्। ह्यः सैन्यसंघर्षविरामे अवाप्ता आसीत् सहमतिः, परं पाकिस्तानम् अकरोत् सहमतेः उल्लङ्घनम्। केन्द्रीयः गृहसचिवः सुरक्षास्थितीनां कृतवान् समीक्षणम्। सीमावर्तिराज्यानां मुख्यसचिवैः सह अभवत् तदीयमुपवेशनम्। IB इत्यस्य निदेशकः अपि अभवत् उपवेशने सम्मिलितः। भारत-पाकिस्तानयोः मिथः सैन्यसंघर्षविरामपरायाः सहमतेः अनन्तरं प्रधानमन्त्र्यावासे महत्त्वपूर्णम् उपवेशनं समाचरितं गतम्। रक्षामंत्री, राष्ट्रीय सुरक्षा परामर्शदाता, सर्वसेनाध्यक्षः अथ त्रयाणां सेनानाम् अध्यक्षाः तत्र अभवन् सम्मिलिताः। प्रशासनेन स्वीकृतः निर्णयः। भविष्ये जातं कीदृशमपि आतङ्क्याक्रमणं युद्धत्वेन गणिष्यते। विदेशमन्त्री अपि उक्तवान्, आतङ्कवादं विरुध्य भारतं दृढं स्थिरं च। भारत-पाकिस्तान-देशयोः मिथः गतसायं संकल्पितस्य सैन्यसंघर्षविरामस्य उल्लङ्घनं पाकिस्तानं वारं कुरुते। विदेशसचिवः विक्रममिस्रिः उक्तवान् यत् नियन्त्रणरेखायाम् अथ अन्ताराष्ट्रियसीमासु पाकिस्तानदेशः विगताभ्यः कतिपयहोराभ्यः परस्परं सहमतेः उल्लङ्घनं कुर्वन् अस्ति। विदेशसचिवः एतदपि संसूचितवान् यत्र संघर्षविरामस्य उल्लङ्घनं कुर्वन् पाकिस्तानदेशः आक्रमणं करोति तत्र तत्र भारतीया सेना समुचितां प्रहारपरां प्रतिक्रियां करोति। अथ कठोरप्रतिक्रियापूर्वकं स्थितिं समाधातुं भारतीयसेना आदिष्टा अस्ति। पिछले कुछ घंटों से इस समझौते का पाकिस्तान की ओर से घोर उल्लंघन हो रहा है। भारतीय सेना जवाबी कार्रवाई कर रही है और इस सीमा अतिक्रमण से निपट रही है। ये अतिक्रमण अत्यंत ही निंदनीय है और पाकिस्तान इनके लिए जिम्मेदार है। हमारा मानना है कि पाकिस्तान इस स्थिति को ठीक से समझे और इस अतिक्रमण को रोकने के लिए तुरंत उचित कार्रवाई करे। सेना ने इस स्थिति पर कड़ी नज़र रखी हुई है और उसे किसी भी अतिक्रमण से निपटने के लिए ठोस और सख्त कदम उठाने के लिए आदेश दे दिए गए हैं। गृहसचिवः गोविन्दमोहनः पाकिस्तान सीमावर्तिराज्यानां मुख्यसचिवैः सह दृश्यश्रव्यमाध्यमेन ह्यः उपवेशनं कृतवान्। सूत्राणाम् अनुसारेण ते सावधानाः भवितुम् अथ सीमायां कीदृशस्यापि गोलिकावर्षणस्य स्थितिं समाधातुं संसूचिताः सन्ति। सहैव स्वस्वक्षेत्रेषु नागरिकरक्षातन्त्राणि सक्रियाणि कर्तुं राज्यानि परामृष्टानि सन्ति। भारत-पाकिस्तानयोः मिथः संघर्षविरामस्य घोषणायाः अनन्तरम् एतत् उपवेशनं जातम् इति अवधानयोग्यम्। सैन्यसंघर्षविरामार्थं परस्परं सहमतेः अनन्तरमपि पाकिस्तानदेशः सततं सहमतेः उल्लङ्घनं कुर्वन् अस्ति। एतस्यामेव शृङ्खलायां नगरोटा सैन्यस्थात्रस्य समीपे सुरक्षाबलानि संदिग्धगतिविधीः अपश्यन्। घटनायाः समनन्तरमेव सुरक्षाबलैः स्थितिं निरीक्ष्य कठोरप्रतिक्रियाम् अकुर्वन्। एतस्याः घटनायाः अवधौ सैन्यस्थात्रे नियुक्तः भटः एकः व्रणितः जातः। यद्यपि सुरक्षाबलं त्वरितप्रतिक्रियां कुर्वत् संदिग्धानाम् अन्वेषणं करोति। प्रधानमंत्री गतसायं नवदिल्लीस्थिते आवासे महत्त्वपूर्णम् एकम् उपवेशनं कृतवान्। एतस्मिन् उपवेशने रक्षामंत्री, राष्ट्रीय सुरक्षा परामर्शदाता, सर्वसैन्याध्यक्षः अथ त्रयाणां सेनानाम् अध्यक्षाः च सम्मिलिताः आसन्। विदेशमंत्री डॉ एस जयशंकरः अथ विदेशसचिवः अपि तत्र उपस्थितौ आस्ताम्। वस्तुतः भारत-पाकिस्तानयोः मिथः सैन्यसंघर्षविरामस्य सहमतेः घोषणायाः अनन्तरमेव एतत् उपवेशनम् अनुष्ठितमासीत्।
भारत-पाकिस्तानयोः मिथः यदा सैन्यसङ्घर्षविरामे सहमतिः उद्घोषिता तदा कमोडोर पदासीनः रघु आर नायरः संसूचितवान् यत् जलस्थलनभेषु सैन्यगतिविधीनां विरामार्थं सहमतिः जाता। एतस्मिन्नेव क्रमे असौ उक्तवान् यत् मातृभूमेः सम्प्रभुत्वस्य अखण्डतायाः च रक्षायै अस्माकं सेना सर्वथा सज्जा प्रतिबद्धाः च सन्ति। पाकिस्तानस्य प्रत्येकं दुष्कृत्यस्य कठोरम् उत्तरं प्रदास्यते इत्यपि असौ उक्तवान्। The Indian Army, the Indian Navy and the Indian Air Force. We remain fully prepared and ever vigilant and committed to defending the sovereignty and integrity of the motherland. Every misadventure by Pakistan has been met with strength, and every future escalation will invite a decisive response. We remain fully operationally ready to launch whatever operations may be required in defense of the nation. भारत-पाकिस्तानयोः मिथः सैन्यसङ्घर्षविरामे सहमतेः अनन्तरं कर्नल सोफिया कुरेशी इत्येषा संसूचितवती यत् भारतेन पाकिस्तानदेशस्य किञ्चिदपि धार्मिकस्थलं क्षतिग्रस्तं न कृतम्। असौ पाकिस्तानसेनायाः मिथ्याकथनानि अपि प्रकाशितवती अथ स्पष्टं कृतवती यत् भारतस्य S-400 इत्येतस्य प्रक्षेपकास्त्रस्य क्षतेः सूचना सर्वथा मिथ्या अस्ति। एषा एतदपि संसूचितवती यत् भारतीयसेनया प्रत्युत्तरे पाकिस्तानस्य 6 संख्याकानि योद्धविमानकेन्द्राणि क्षतिग्रस्तानि कृतानि आसन्। इंडियन आर्म फोर्सेस ने पाकिस्तान को बहुत भारी नुकसान पहुंचाया। उनके मिलिट्री इंफ्रास्ट्रक्चर्स को, चाहे वो लैंड एसेट्स हो या फिर उनके एयर एसेट्स। यही नहीं, इंडियन आर्म फोर्सेस ने पाकिस्तान की एयरफील्ड्स स्कर्दू, जकोबाबाद, सरगोदा और बुलारी को बहुत नुकसान पहुंचाया। पाकिस्तान के एयर डिफेंस सिस्टम, रडार सिस्टम, उनको भी एयर स्पेस में अनटेनेबल किया। लाइन ऑफ कंट्रोल के पास पाकिस्तान के कमांड एंड कंट्रोल लॉजिस्टिक इंस्टॉलेशंस और उनके मिलिट्री इंफ्रास्ट्रक्चर्स, मिलिट्री पर्सनल्स का इतना भारी नुकसान हुआ कि पाकिस्तान की ऑफेंसिव व डिफेंसिव कैपेबिलिटी को नष्ट कर दिया गया। इंडियन आर्म फोर्सेस पूरी तरह से तैयार है, सतर्क है और भारत की संप्रभुता और अखंडता की रक्षा के लिए पूरी तरह से कमिटेड है। तत्रैव विंग कमांडर पदासीना व्योमिका सिंहः असूचयत् यत् भारतीय सशस्त्रबलानां लक्ष्यं भारतविरोधे सञ्चाल्यमानासु गतिविधिषु संलिप्तानि आतंकवादी केन्द्राणि एव आसन् इति। India is a secular nation and the Indian Armed Forces are a reflection of our constitutional values. We hold every place of worship of all faiths in the highest regard. Our operations have been aimed exclusively at terrorist camps and facilities being used for anti-India activities. No religious sites, I repeat, no religious sites have been targeted by the Indian Armed Forces. अथ अन्ते प्रवाहमयस्वरेण अवलोकयन्तु गतसाप्ताहिकीः काश्चन वार्ताः। भारत-पाकिस्तान-देशयोः संघर्षकाले दिल्ल्याम् उपवेशनानां क्रमः प्रवर्तमानः। परिवर्तमाने घटनाक्रमे प्रशासनस्य अस्ति सर्वथा दृष्टिः। यथासमयं भारतीयसेना, विदेशमन्त्रालयः च पत्रकारवार्ताम् आयोज्य वस्तुस्थितिं सूचयतः। पाकिस्तानदेशेन जम्मू, गुरुदासपुर, जैसलमेर, बाड़मेर इत्येतानि स्थलानि समेत्य बहुत्र पुनरपि कृतः ड्रोन यन्त्रैः आक्रमणप्रयासः। भारतेन पाकिस्तानस्य आक्रमणयोजना विफलीकृता। सीमावर्तिषु क्षेत्रेषु सुरक्षाबलम् इतोपि जातं सावधानम्। सुरक्षायै तावत् 30 अधिकानि विमानपत्तनानि नागरिकेभ्यः मे मासस्य 14 दिनाङ्कं यावत् पिहितानि। यूरोप दिवस समारोहे सहभागं कुर्वन् विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान् यत् आतङ्कवादः कथमपि न सहिष्यते। आतङ्कवादं सम्मुखीकर्तुं ये देशाः भारतार्थं सहयोगं कुर्वन्ति तेभ्यः आभारम् अपि प्रकटितवान् असौ। पहलगामातङ्कि आक्रमणस्य प्रतीकारक्रमे भारते समाचरितं सिन्दूराभियानं। पाकिस्तानस्य आतङ्कि केन्द्राणि प्रक्षेपास्त्रैः ध्वस्तीकृतानि। तावत् भारते विविधेषु स्थानेषु मॉक ड्रिल्स इति सुरक्षाभ्यासाः आयोजिताः अथ वायवीयाक्रमणपरः सञ्चेतनाध्वनिः अपि श्रावितः। केषुचित् राज्येषु दीपनिर्वाचनपरः ब्लैकआउट इति अन्धकाराभ्यासः अपि समाचरितः।
सिन्दूराभियानक्रमे प्रशासनेन आकारितं सर्वदलीयम् उपवेशनं सर्वदलीयैः नेतृभिः प्रशासनं प्रति प्रदर्शितं समर्थनम् अथ सैन्यबलानां शौर्यः प्रशस्तः। रक्षामन्त्री राजनाथ सिंहः भारतीयसेनां भृशं प्रशंसितवान्। असौ उक्तवान् यत् भगवतः हनुमतः आदर्शान् वयं पालितवन्तः, वयं तान् एव मारितवन्तः ये अस्माकं निर्दोष नागरिकान् मारितवन्तः। वर्तमाने संघर्षकाले विविध मन्त्रालयाः विभागानां समीक्षणं कुर्वन्तः सन्ति। कृषिमन्त्री शिवराज सिंहः चौहानः उक्तवान् अन्नभण्डारः पूर्णः अस्ति, कस्यापि वस्तुनः नास्ति न्यूनता। स्वास्थ्यमन्त्री जेपी नड्डा अपि आपत्कालिकीः स्वास्थ्यगतसज्जताः समीक्षितवान्। भारत-पाकिस्तानयोः संघर्षस्य अध्यन्तर्जालं प्रसार्यमाणानि मिथ्याचलचित्राणि नैव विश्वासयोग्यानि। जनसञ्चारमाध्यमेषु नैव विश्वसन्तु देशवासिनः। अथ स्वयमपि संघर्षसम्बद्धानि चलचित्राणि न प्रसारयितुं प्रशासनेन जनाः अध्यर्थिताः। पत्रसूचनाकार्यालयः तावत् तथ्यसत्यापनं निरन्तरं कुरुते। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।